शन्नो मातः पवताम् मातरिश्वाशन्नस्तपतु सूर्यः अहानिशम्भवन्तु नः शगुम् रात्रिः प्रतिधीयताम् शमुषा नो व्युच्चतु शमादित्य उदेतु नः शिवा नः शन्तमा भव सुमृडीका सरस्वती माते व्योमसन्दृशी इडायैवास्त्वसि वास्तु मद्वास्तु मन्तो भूयास्ममावास्तोश्चित्स्मह्यवास्तु स भूयाद्योऽस्मान्द्वेष्टियम् च वयम् द्विष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठायाश्चित्स्मह्यप्रतिष्ठः स भूयाद्योऽस्मान्द्वेष्टियम् च वयम् द्विष्मः आवातवाहि भेषजम् विवातवाहि यद्रवः त्वगुम् हि विश्वभेषजो देवानाम् दूत ईयसे द्वाविमौ वातौ वात आसिन्धोरापरावतः दक्षम् मे अन्य आवातु परान्यो वातु यद्रवः यददो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो मह आवह वात आवातु भेषजम् शम्भोर्मयो भोर्नो हृदे प्रण आयोगुंसितारिषत् इन्द्रस्य गृहोऽसितम् त्वा प्रपद्ये स गुस्साश्वः सह यन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भूर्भुवः सुवः प्रपद्ये वायुम् प्रपद्येनार्तान् देवताम् प्रपद्येष्मानमाखणम् प्रपद्ये प्रजापतेर्ब्रह्मकोशम् ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् अवुर्वन्तरम् बृहदग्नयः पर्वताश्च यया वात स्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्तिमानसानि प्राणापानौ मृत्योर्मापातम् प्राणापानौ मामाहासिष्टम् मयि मेधाम् मयि प्रजाम् मय्यग्निस्तेजो दधातु मयि मेधाम् मयि प्रजाम् मयीन्द्र इन्द्रियम् दधातु मयि मेधाम् मयि प्रजाम् मयि सूर्योऽभ्राजो दधातु द्युभिरक्तुभिः परिपातमस्मानरिष्टेभिरश्विना सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धुः पृथिवी उत द्यौः कया नश्चित्र आभुवदूती सदा वृधः सखा कया सचिष्ठया वृता कस्त्वा सत्यो मदानाम् मगुम्हिष्ठो मत्सदन्धसः दृढाचिदारुजे वसु अभीषु नः सखीनामभिता जरितॄणाम् शतम् भवास्यूतिभिः वयः सुपर्णा उपसेदुरिन्द्रम् प्रियमेधार्षयो नाधमानाः अपद्वान्तमूर्नुहि पूर्धि चक्षुर्मुमुध्यस्मान्निधयेव बद्धान् शन्नो देवीरभिष्टय आपो भवन्तु पीतये संयोरभिश्रवन्तु नः ईशानावार्याणाम् क्षयन्तीश्चर्षणीनाम् अपोयाचामि भेषजम् सुमित्रा न आपपोषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान्वेष्टियम् च वयम् द्विष्मः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः
उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपो जनयथा च नः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचगुम् समयतु अन्तरिक्षगुम् शान्तम् तद्वायुना शान्तम् तन्मे शान्तगुम् शुचगुम् समयतु यौ शान्ता सादित्येन शान्ता सा मे शान्ता शुचगुम् समयतु पृथिवी शान्तिरन्तरिक्षगुम् शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तयाहगुम् शान्त्या सर्वशान्त्या मह्यम् द्विपदे चतुष्पदे च शान्तिम् करोमि शान्तिर्मे अस्तु शान्तिः येह श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यम् धर्मश्चैतानि मोत्तिष्ठन्तमनोत्तिष्ठन्तु मामाविश्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यम् धर्मश्चैतानि मामाहासिषुः उदायुषा स्वायुषो दोषधीनागुम् रसेनोत्पर्जन्यस्य सुष्मेणोदस्थाममृतागुम् अनो तच्छक्षुर्देवहितम् पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतम् जीवेम शरदः शतम् नन्दाम शरदः शतम् मोदाम शरदः शतम् भवाम शरदः शतगुम् शृणवाम शरदः शतम् प्रभ्रवाम शरदः शतमजीतास्याम शरदः शतम् जोक्षसूर्यम् दृशे यमुदगान्महतोर्नवाद्विभ्राजमानः शरीरस्य मध्यात्समावृषभो लोहिताक्षः सूर्यो विपश्चिन्मनसा पुनातु ब्रह्मणश्चोतन्यसि ब्रह्मण आनीस्थो ब्रह्मण आवपनमसि धारितेयम् पृथिवी ब्रह्मणा मही धारितमेनेन महदन्तरिक्षम् दिवम् दाधार पृथिवीगम् स देवान्यदहम् वेद तदहम् धारयामि मामद्वेदोऽधिविश्वसत् मेधामनीषे मा विशतागुम् समीचीभूतस्य भव्यस्यावरुध्यै सर्वमायुरयाणि सर्वमायुरयाणि आभिर्गेर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अधते स्याम ब्रह्म प्रावादिष्म तन्नो माहासीत् ॐ शान्तिः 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 हरिः ॐ